ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र षड्लिङ्गप्रकरणे भवामः। षड्लिङ्गप्रकरणे अपि अजन्तपुल्लिङ्गप्रकरणे भवामः। अजन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे तत्र 9विंशः पाठः अथवा 29 पाठः गतपाठः प्रवृत्तः। तस्मिन् 29 पाठे सर्वादौ तावत् जसः शी इति सूत्रस्थः विचारः अस्माभिः कृतः। तत्र जसः स्थाने शी भवति इति तु सत्यं, परन्तु जसः स्थाने यः अयं शी इति आदेशः, सः शी इति आदेशः तत्र अनेकाल्त्वात् प्रवर्तते वा सर्वादेशत्वात् अथवा शित्वात् प्रवर्तते वा, नाम सः सर्वादेशः अनेकाल्त्वात् प्रवर्तते वा शित्वात् प्रवर्तते वा इति जिज्ञासायां तत्र अस्माभिः सिद्धान्तः विचारितः यत् अयं शी इति आदेशः अनेकाल्त्वादेव प्रवर्तते, शित्वात् न प्रवर्तते। यद्यपि शी इत्यस्मिन् शकारः इतसंज्ञकः एव, परन्तु यावता जसः स्थाने तत्र शी इति आदेशत्वेन न विहितः स्यात् तावत् पर्यन्तं तस्मिन् प्रत्ययत्वं न सम्भवति। प्रत्ययत्वं तस्मिन् न सम्भवति इति कृत्वा लशक्वतद्धिते इत्यनेन तस्य शकारस्य इतसंज्ञा अपि न कर्तुं शक्यते। अतः प्रकृते अनेकाल्त्वादेव आदौ सर्वादेशः भवति वक्तव्यः। अतः तत्र आदौ जसस्थाने शी इति आदेशः भवति, ततः परमेव तस्य इतिसंज्ञा भवति। अपि च अर्वणस्रसावनयः इत्यादौ नानुबन्धकृतमनेकाल्त्वम् इति एतां परिभाषां पुरस्कृत्य अस्माभिः यथा तस्य तृ इति आदेशस्य ऋ इति अनुबन्धसहितस्य अनेकाल्त्वं न गृह्यते, अत एव समग्रस्यापि स्थाने तत्र अर्वन् इत्यस्य समग्रस्यापि स्थाने तत्र तृ इति आदेशः न भवति। कुतः? यतः तत्र ऋवर्णः इतसंज्ञकः इति कृत्वा तस्य तु लोपः भवति। अपि च इतसंज्ञासहितस्य इतसंज्ञक ऋवर्णसहितस्य तस्य तृ इत्यस्य अनेकाल्त्वं न परिगण्यते, नानुबन्धकृतम् अनेकाल्त्वम् इति नियमेन। सम्यक्। प्रत्याहारेषु अपि इतसंज्ञकानां ग्रहणं न भवति। अयम् एकाल् वा अनेकाल् वा इति निर्णयार्थम् अपि अनुबन्धानां ग्रहणं न भवति इति एकाल्त्व अथवा अनेकाल्त्वनिर्णयायापि अनेकाल्त्वनिर्णयम् इत्येव वक्तव्यम्। अनेकाल्त्वनिर्णयायापि तत्र एते इतिसंज्ञकाः नैव परिगण्यन्ते इति परिभाषा नानुबन्धकृतमनेकाल्त्वम्। सा परिभाषा अपि तत्र नाम प्रकृते
तावत्पर्यन्तं प्रवृत्तिं नार्हति यावत्पर्यन्तं शी इत्यत्र विद्यमानः शकारः अनुबन्धत्वं न प्राप्नुयात्, इतसंज्ञकत्वं न प्राप्नुयात्। तस्य च इतसंज्ञा तदैव यदा जसस्थाने सः शी इति आदेशत्वेन लभ्यते, ततः परं तस्य लोपः भवति, अङ्गीक्रियते। परन्तु ततः पूर्वं तु तस्य अनेकाल्त्वम् अस्त्येव इतसंज्ञायाः अभावात्। जसः स्थाने शी इति आदेशानन्तरमेव तत्र तस्य इतसंज्ञा अथवा अनुबन्धत्वं सम्पन्नं भवति। इतसंज्ञत्वात् लोपः च तस्य सम्पन्नः भवति इति विशेषः व्याख्यातुः तत्र पङ्क्तिभिः अस्माभिः गतपाठे पठितः। तदनन्तरं तदेव सर्वनाम्नः स्मै इति चतुर्थी विभक्तेः एकवचने रूपं साधितं सर्वस्मै इति। तत्र रामाय इति वद सर्वाय इति न भवति। अतः ततः च परं ङसिञोः स्मात् स्मिनौ इति सूत्रं पठितं। सर्वनाम्नः परतः यः ङसि तस्य स्थाने स्मात् इति भवति, यश्च ङि तस्य स्थाने स्मिन् इति भवति। अतः सर्वस्मात् इति पञ्चमी विभक्तेः एकवचने रूपं निर्मितं। स्मिनादेश विधानयुक्तं रूपं तु अस्माभिः सप्तमी विभक्तेः एकवचने पठिष्यते, सर्वस्मिन् इत्यत्र। ततः च परम् आमि सर्वनाम्नः सुट् इति सूत्रस्य अस्माभिः पदच्छेदः, तस्य अर्थः च ज्ञातः। तत्र च कश्चन विशेषः कः नाम, सूत्रार्थः यथा मूले कृतः तथैव क्रियेत। कथं कृतः? अवर्णान्तात् परस्य सर्वनाम्नः विहितस्य आमः सुडागमः स्यात् इत्युक्तम् खलु। यदि तु अवर्णान्तात् सर्वनाम्नः विहितस्य इति व्याख्यानं कुर्मः, सर्वनाम्नः तत्र अवर्णान्तात् परस्य सर्वनाम्नः इति न यदि वदामः, तर्हि तु तत्र उक्तं व्याख्यात्रा येषां तेषाम् इत्यादौ सुडागमः न भविष्यति। कुतः? यतः तत्र विद्यमानः यः मूलशब्दः सः तु दकारान्तः, पश्चात् तस्य स्थाने अकारः लभ्यते तदादिनामः इत्यनेन, परन्तु पूर्वं तु तस्य दकारान्तता एव भवति। अतः अवर्णान्तात् नाम सः मूलावस्थायामेव सर्वनामशब्दः अवर्णान्तः भवति, तस्मात् परतः विद्यमानस्य आमः सुडागमः इति यदि व्याख्यानं कुर्मः, तर्हि तु येषां तेषाम् इत्यत्र सुट् न स्यात्। सुट् न स्यात्, तर्हि येषां तेषाम् इति अनयोः द्वयोः प्रयोगयोः यः षकारः अस्ति श्रूयमाणः सः कः? सः सुडेव खलु। एवं खलु, तस्य सुटः अवयवभूतः सकारः, तस्य एव खलु षकारः जायते। तदनन्तरमेव येषां तेषां सर्वेषाम् इति च अस्माभिः साधयिष्यते इत्यादीनि रूपाणि सिद्ध्यन्ति। एवं खलु। तदेव तत्र व्याख्यात्रा च उक्तं, गतपाठस्य अन्तिमा पङ्क्तिः आसीत्, तत्र आमो दकारान्तात् विहितत्वात्। नाम यः आम् तत्र विहितः वर्तते सः तु दकारान्तात् विहितः वर्तते। यद् तद् इति तत्र न अकारान्तः शब्दः, सः तु पश्चात् अकारान्तः तत्र सम्पद्यते इति। यथा सूत्रार्थः कृतः वर्तते अवर्णान्तात् परस्य सर्वनाम्नः विहितस्य सुडागमः, एवं रीत्या अर्थकरणे अवर्णान्तात् परस्य, एवं रीत्या परस्य इति शब्दनिवेशपूर्वकं सूत्रार्थकरणे तु तत्र यद् तद् इति आभ्यां शब्दाभ्यां यदा एतौ शब्दौ अकारान्ततां प्राप्नुतः ततः परमपि प्रकृते सुडागमः अर्हति भवितुम् इति। अतः इति तत्र
एतावान् विशेषः गतपाठे कश्चन अस्माभिः पठितः वर्तते। अयञ्च नवविंशः पाठः अजन्तपुल्लिङ्गप्रकरणस्य सम्पन्नः। अधुना तावत् तत्र 30 पाठः अथवा 30तमः पाठः अजन्तपुल्लिङ्गप्रकरणस्य अस्य भवति तत्र आरब्धः। तत्र अस्मिन् पाठे अग्रिमपङ्क्तिमादाय वयं प्रवर्तामहे। तदेव आमिसर्वनाम्नः सुट् इत्यत्र एव विचारः प्रचलति। कथयति सर्वनाम्नः परस्य इति तु न व्याख्यातम्। किमुक्तम्? अकारान्तात् परस्य सर्वनाम्नः एवं रीत्या व्याख्यानं कृतं वर्तते। परन्तु सर्वनाम्नः परस्य इत्येवं रीत्या व्याख्यानं न कृतं वर्तते। कथयति तथा सति वर्णाश्रमेतराणाम् इत्यसिद्धेः इति अग्रे मूले एव स्पष्टी भविष्यति इति। यदि सर्वनाम्नः परस्य इति यदि कथयामः तदा तदेव वर्णाश्रमेतराणाम् इत्यादौ अपि सुट् प्रसङ्गः स्यात्। अपि च वर्णाश्रमेतराणाम् इत्येव प्रयोगः अपेक्षितः, वर्णाश्रमेतरेषाम् इति प्रयोगः नापेक्षितः, यतः तस्य अन्ते तत्र इतर इति शब्दः वर्तते। एवं खलु? स च सर्वनामशब्दः भवति डतर प्रत्ययान्तत्वात्। एवं खलु? तर्हि तस्य सिद्धिः न स्यात् इति मूले अग्रे मूले एव वयम् एतत् करिष्यामः अथवा स्पष्टी भविष्यति। मूले एव ग्रन्थकारः एतस्मिन् विषये तत्र चिन्तनं करिष्यति। एवं किल? अतः तर्हि तद् अग्रे यदा मूले प्रायः द्वन्द्वे च इत्यादौ विचारः करिष्यते, तर्हि तत्र अग्रे यदा अयं विचारः आगमिष्यति तत्रैव वयम् इतोपि पूर्णतया अस्य विचारस्य स्पष्टतां करिष्यामः। तत्र पूर्णतया अयं विषयः स्पष्टतां गमिष्यति। यत् सर्वनाम्नः परस्य इति न व्याख्यातं, परन्तु अवर्णान्तात् परस्य सर्वनाम्नः इति व्याख्यातम्। अवर्णान्तात् परस्य सर्वनाम्नः, न तु सर्वनाम्नः परस्य। उभयोः कश्चन भेदः वर्तते। यद्यपि अवर्णान्तः यः सः सर्वनाम अपि भवत्येव, अत एव सूडागमः भवति, परन्तु तत्र कश्चन सूक्ष्मः भेदः सप्रयोजनः कश्चन भेदः वर्तते एवं रीत्या सूत्रार्थकरणे। तद् अग्रे मूले एव स्पष्टी भविष्यति। तर्हि यदा मूले आगमिष्यति तत्रैव चर्चयिष्यामः। सद्यः शङ्कायाः बीजं यत् व्याख्याता अस्माकं बुद्धौ स्थापितवान् अस्ति तद् बीजं तथैव बुद्धौ स्थापयामः, आरोपयामः। अग्रे तद्बीजं वृक्षत्वं समवाप्य फलवत् भविष्यति, अतः सः न फलं किम् अवगमनं फलम् अस्माभिः अग्रे लप्स्यते। भवतु नाम अग्रे कथयति एत्वषत्वे इति। तत्र मूले यदि पश्यामः तदा ज्ञायते एत्वषत्वे नाम कस्यां स्थितौ सुडागमः परम् इदम् उच्यमानं वर्तते। सर्व आम् सुट्, आमः सुट् टित्वात् आद्यवयवः, एवं खलु? सुटः स इति अवशिष्यते इत्युक्तमेव। सर्व स आम्, सर्वसाम् इति स्थितिः जाता। तदनन्तरं बहुवचने झल्येत्। मूले पश्यन्तु एत्वषत्वे, एत्व नाम बहुवचने झल्येत् इत्यनेन, तदेव व्याख्याता कथयति बहुवचने झल्येत् इत्येत्वं नाम तेन एत्वं प्रकृते भवति। अग्रे कथयति सन्निपातपरिभाषा त्वत्र न प्रवर्तते। एवं खलु? एवं किल? सन्निपातलक्षणः विधिनिमित्तं तद्विघातस्य। एवं किल? एतं नाम सर्व इति शब्दे यः
सर्वनामशब्दः तद्गतश्च अकारान्तत्वधर्मः तद्गतम् अकारान्तत्वं वा तदुपजीव्य उत्पन्नः अथवा तदाश्रित्य यः उत्पन्नः अयम् अथवा तन् सन्निपातमाश्रित्य उत्पन्नः यः अयं सुट् सः तस्य एव विघातकः न भवति, तस्य अकारस्य एत्वं कर्तुं कारणं न भवति। एवं खलु? तर्हि परिभाषायाः प्राप्तिः अस्ति, तथापि सा अत्र न प्रवर्तते इति बहुवचने झल्येत् इत्यत्र उक्तं। नाम कुतः न प्रवर्तते? सा बहुवचने झल्येत् इत्यत्रैव कथितं। तदेव तत्र किं कथितं भवन्तः स्मरेयुः, तन्नाम तदेव हलि सर्वेषाम् इदीनि ज्ञापकानि तत्र दत्तानि। यदि सा परिभाषा अत्र प्रवृत्तिम् अर्हेत एव तर्हि हलि सर्वेषाम् इत्यस्मिन् सूत्रे अथवा अधः सर्वेषाम् इत्यस्मिन् सूत्रे वा सर्वेषाम् इति सुटिपरतः एत्वयुक्तं कार्यं किमर्थं सूत्रकारः कुर्यात्? न कुर्यात् खलु, परन्तु तथापि कृतवान् इति अनेन किं ज्ञायते? यत् सा परिभाषा प्रकृते न प्रवर्तते, सा अनित्या इति तु अस्माभिः पूर्वमपि प्रतिपादितमेव। रामाय इत्यत्र कष्टाय क्रमणे इति ज्ञापनेन तस्याः अनित्यत्वमपि अस्माभिः प्रतिपादितं। तर्हि लक्ष्यम् अनुरुध्य एव एषा परिभाषा स्वकीयां प्रवृत्तिं कर्तुम् अर्हति, नान्यथा। सम्यक्। तर्हि का स्थितिः जाता? यत्त्वं विहितं सर्वेषां, तदनन्तरं षत्वम् अपि भवति इति मूले उक्तं खलु। अतः तत्र व्याख्याता कथयन्नस्ति आदेशप्रत्यययोः इति षत्वं सुटः अपि सुटोपि भवति। कुतः? अग्रे गच्छति तदागमास्तद्ग्रहणेन गृह्यन्ते इति। तदागमास्तद्गुणीभूतास्तद्ग्रहणेन गृह्यन्ते इति भवति परिभाषा। तस्याः एव सारल्येन अत्र रूपं लिखितं वर्तते। किं? तदागमास्तद्ग्रहणेन गृह्यन्ते नाम तस्य आगमः अथवा तेषाम् आगमः तद्ग्रहणेन नाम तस्य ग्रहणेन एव गृह्यन्ते, नाम येषां ते आगमाः विहिताः भवन्ति तेषां यः धर्मः अथवा यन्नाम यदस्तित्वं तेनैव धर्मेण तेनैव नाम्ना तेनैव अस्तित्वेन वा तेषामपि आगमानां ग्रहणं भवति, तेभ्यः पृथक्तेन भवन्ति इति। एवं खलु कथयति इति प्रत्ययावयवत्वादिति भावः इति। तर्हि आम् इत्यस्य विहितः सुट्, आम् इति एकः प्रत्ययः, तस्य प्रत्ययस्य सुडागमो भवति, तस्य स इति अवशिष्यते। स च सकारः तत्र यः वर्तते सः आमः विहितः इति कृत्वा तस्यैव अवयवभूतः। तर्हि आमी यः धर्मः सः सर्वोऽपि अस्य सुटः अपि वर्तते, तस्मात् पृथक् नास्ति अयम्। आम् यदि प्रत्ययः तर्हि सः सुट्सहितोऽपि प्रत्ययः एव वर्तते। सुट्सहितस्यापि आमः प्रत्ययत्वं वर्तते इति कृत्वा प्रत्ययावयवत्वात् नाम अयं सुट् प्रत्ययस्य अवयवभूतः सम्पद्यते यदि तर्हि प्रत्ययावयवत्वात् आदेशप्रत्यययोः इत्यनेन सूत्रेण तस्य सकारस्य षत्वं भवति इति। सम्यक्। अतः तत्र सर्वेषाम् इति रूपं सिद्धं भवति। मूले उक्तं सर्वेषाम् इति। ततः अग्रे मूले सर्वेषाम् इति यद्रूपम् उक्तं तस्य तु रूपसिद्धिः सम्पन्ना। अग्रे कश्चन विशेषः अस्ति अत्र उच्यमानः। कथयति ननु आमि इति सप्तमीनिर्देशसामर्थ्यात् तस्मादित्युत्तरस्य इति न प्रवर्तते। एवं खलु?
अस्माभिः उभयनिर्देशे पञ्चमीनिर्देशो बलीयान् परत्वात् इति परिभाषाबलात् अवर्णान्तात् परस्य सर्वनाम्नः विहितस्य आमः सुडागमः स्यात् इति। आमि इति यत् सप्तम्यन्तम् अत्र श्रूयते सूत्रे, तस्य षष्ठ्यन्ततया अर्थः स्वीकृतः युक्त्या। युक्तिश्च उभयनिर्देशे पञ्चमीनिर्देशो बलीयान् इति वर्तते, या च अस्माभिः डहसी धुट् इत्यादि सूत्रपठनवेलायां पठिता। तथापि कथयति, किं कथयति पश्यन्तु, पक्षम् उपस्थापयति। आमि इति सप्तमीनिर्देशसामर्थ्यात् तस्मादित्युत्तरस्य इति न प्रवर्तते, नाम तस्मादित्युत्तरस्य इत्यस्य प्रकृतिप्रवृत्तिः न भवति कथयति। ततश्च आमि परे प्रकृतेरेव सुडागमः युक्तः इति चेत् न तथा, नाम पूर्वपक्षी एव इदं सर्वं वदन् अस्ति। नाम आमि परे नाम तस्मिन् इति निर्दिष्टे पूर्वस्य इत्यस्याः एव परिभाषायाः वचनम् अङ्गीकृत्य आमि इति सप्तमी निर्देशसामर्थ्यात् प्रकृतेरेव सुडागमः युक्तः। प्रकृतिः का? सर्व इति, तस्याः एव सुडागमः युक्तः इति चेत् न, नाम इति यदि भवता उच्यते तर्हि तन्न युज्यते। कुतः कथयति? सप्तमीनिर्देशस्य त्रयस्त्रयः इति उत्तरार्थम् आवश्यकत्वादिति भावः। सप्तमीनिर्देशः यः सप्तमी एकवचनस्य, नाम आमि इत्यत्र या सप्तमी कृता खलु, तस्य सप्तमी विभक्तेः एकवचनस्य ङसिङ्योः क्षन्तव्यः, सप्तमी एकवचनस्य त्रयस्त्रयः इति उत्तरार्थं, नाम इतः अग्रे सूत्रं वर्तते किं, त्रयस्त्रयः, त्रिशब्दस्य त्रयस् इति आदेशो भवति आमि परतः इति उत्तरार्थम् आवश्यकत्वात्, नाम तद् उत्तरसूत्रे तस्य अपेक्षा वर्तते। तत्र आमि परतः त्रिशब्दस्य स्थाने त्रयस् इति आदेशः स्यात्, त्रयाणाम् इति रूपं यथा सिद्ध्येत् तदर्थम्। तदर्थं तत्र आमि इत्यस्य पदस्य अपेक्षा वर्तते एव, अतः तस्य सप्तम्यन्तस्य प्रकृते पाठः कर्तव्यः एव इति एकं प्रयोजनम्। अन्यच्च यदि इदं प्रयोजनं नापि अभविष्यत् तर्हि तदेव डहसी धुट् इतिवत् प्रकृते अपि उभयनिर्देशे पञ्चमीनिर्देशो बलीयान् इति परिभाषां पुरस्कृत्य नूनमेव तत्र पञ्चम्याः एव बलीयस्त्वं, सप्तम्यास्तु तत्र निराकृतिः भवितुम् अर्हति स्म, क्रियते चापि। परन्तु एकेन आमि इति सप्तम्यन्तेन तत्र अग्रिमसूत्रे अपि प्रयोजनं साधनीयं वर्तते, त्रयस्त्रयः इति, त्रयाणाम् इत्यादि रूपाणां सिद्ध्यर्थं। तदपि च प्रयोजनं सिद्धं यथा भवतु तदर्थं प्रकृतसूत्रे आमि इति सप्तम्यन्तमेव पठनीयम्। यद्यपि अत्र आमि परतः इति अर्थः नास्ति, सर्वनाम्नः परतः यः आम् तस्य सुडागमः इत्येव अर्थः अत्र सप्तम्याः स्वीक्रियते, तस्य आमः इत्येव। परन्तु उत्तरवर्तिनि सूत्रे त्रयस्त्रयः इत्यत्र आमि इति सप्तम्यन्तमेव अपेक्षितम्। एवं खलु, यतः तत्र आमि परतः त्रय इति आदेशे सति, त्रयादेशे सति त्रयाणाम् इति रूपं सिद्धं भवति। तदर्थम् आमि इति सप्तम्यन्तस्य तत्र अपेक्षा भवत्येव, अतः विचिन्त्य एव सूत्रकारेण आमि इति प्रकृते पठितं वर्तते इति। एवं खलु। ततः अग्रे कथयति, सप्तम्येकवचनस्य ङसीङ्योः स्मात्स्मिनौ इति स्मिन्नादेशं सिद्धवत् कृत्याः इति।
मानवः। तत्र किं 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 रूपं मूले कथितवान्? सर्वस्मिन् तावदेव। व्याख्याता तत्र तदेव कथयन्नस्ति, नाम अत्र मुख्यं सूत्रं यदपेक्षितं तत् सूत्रं पूर्वं पठितम् अस्ति। किं तद्? ङसियोः स्मात्स्मिनो पञ्चमे विभक्तेः एकवचनस्य रूपसाधनाय इदं सूत्रम् अस्माभिः पठितं। सम्यक्। सर्वस्मात् इति प्रकृते सर्वस्मिन् इत्यत्र तत्र स्मिन् इति आदेशः ङि इत्यस्य स्थाने भवति। सर्वस्मिन् मेलनेन सर्वस्मिन्, नाम निष्पन्नं यद्रूपं सिद्धं स्मिन्नादेशादिकं विधाय सम्भवति तद् तादृशं सिद्धं रूपं स्वीकृत्य साक्षादेव मूले सर्वस्मिन् इति उक्तवान्। कुतः? तत्सम्बन्धीनी या मुख्या व्यवस्था अस्ति सा व्यवस्था पूर्वमेव ग्रन्थकारेण सूचिता वर्तते इति। सम्यक्। ततः अग्रे कथयति शेषं रामवत्। शेषमिति व्याख्याता तु कथयति शेषमिति, मूले उक्तं खलु शेषं रामवत्। अवशिष्टं यद्रूपं तदत्र रामशब्दवत् ज्ञातव्यम् इति इत्यर्थः। अग्रे उक्तं शिष्यते इति शेषं। शेषशब्दस्य कथयति सिद्धिं। शेषं रामवत् इत्युक्तं खलु, तद्विषये कथयति शिष्यते इति शेषं कर्मणि घञ्, नाम शिश्ल् इति धातुः भवति, तस्य शिष इति अवशिष्यते, तस्मात् घञ् प्रत्ययः भवति, तस्य अ इति अवशिष्यते। पुगन्तलघुपदस्य च इत्यनेन सूत्रेण शिष इत्यत्र यः शकारोत्तरवर्ती इकारः तस्य गुणः क्रियते। शेष अशेष सु अं पूर्वरूपादिकं विधाय शेषम् इति भवति। अग्रे कथयति घञजबन्ताः पुंसि इति तु प्रायिकम् इति भावः। लिङ्गानुशासने घञ् प्रत्ययान्तानां पुल्लिङ्गत्वम् उच्यते। तर्हि शेष इत्यत्रापि घञ् प्रत्ययः इत्युच्यते कर्मणि घञ्, एवं खलु। तथा चेत् घञ् प्रत्ययान्ततया लिङ्गानुशासनस्य घञ्जबन्ताः, एवं खलु। घञजबन्ताः पुंसि इति सूत्रेण कुतः शेषशब्दस्य पुल्लिङ्गत्वं न स्यात् इति तत्र समाधाने कथयति किं घञजबन्ताः पुंसि इति तु प्रायिकं, नाम सः नियमः तु प्रायशः प्रवर्तते, क्वचित् नापि प्रवर्तते इत्यर्थः। प्रायिकं वर्तते, बहुत्र प्रायशः प्रवर्तते, परन्तु क्वचित् तस्य प्रवृत्तिः नापि दृश्यते। अतः एतादृशानां कृते प्रायिकम् इति वदामः। समीचीनम्। अतः एव प्रकृते शेषं रामवत् इति उक्तवान्, न तु शेषः रामवत् इति। शेषः अपि भवत्येव, तत्र क्लेशो नास्ति, पुल्लिङ्गे अपि भवितुम् अर्हति, परन्तु क्वचित् नपुंसकलिङ्गे अपि अयं प्रयोगः दृश्यते इति। तत्र उणादिविषये घयजमन्ताः पुंसि इति नैव, घयजमन्ताः पुंसि इत्यादि लिङ्गानुशासने यानि सूत्राणि एतादृशानि वा सूत्राणि उक्तानि वर्तन्ते, तानि सार्वत्रिकनियमपरायणानि न सन्ति इति एषः कथयन्नस्ति। इति तु प्रायिकम् इति भावः। एषोपि तथा धैर्येण इदं विषयं कथयन्नस्ति। तत्र व्याख्याता अथवा तथा नपुंसकलिङ्गे शेषशब्दस्य प्रयोगं कुर्वन्नस्ति इति चेत् सः अपि कथं लिखन्नस्ति, नाम तस्मिन् समये ततः प्राक्तनसमये तत्र अस्य नपुंसकलिङ्गेपि व्यवहारः श्रुतः स्यात् व्याख्यात्र। पुल्लिङ्गे तु श्रुतः स्यादेव, परन्तु नपुंसकलिङ्गे अपि श्रुतः स्यादेव। अतः एवं नपुंसकलिङ्गे अपि सः व्यवहारं दृष्ट्वा प्रायिकत्वमिति नियमं स्वीकृत्य च एवं रीत्या कथयन्नस्ति इति। अग्रे कथयति एवमिति सर्वशब्दवदित्यर्थः। मूले उक्तं खलु एवं विश्वादयोऽप्यदन्ताः
नाम विश्वादयः शब्दाः ये सन्ति अदन्ताः ते अपि एवमेव सिद्ध्यन्ति इत्यर्थः। नाम एषु 35 सर्वादिषु शब्देषु सर्वशब्दविषये एकमुक्तं, तद्वत् तत्र अन्ये ये केऽपि अकारान्ताः दृश्यमाणाः वर्तन्ते तेषां पुल्लिङ्गे एवमेव व्यवस्था ज्ञातव्या, सर्वनामव्यवस्था या अस्माभिः एतावता पठिता। एवं विश्वादयोऽप्यदन्ताः, विश्व इत्यादयः ये अन्ये शब्दाः पठिताः वर्तन्ते तेषाम् अदन्तानाम् अकारान्तानां विषये अपि एतादृशी व्यवस्था एव अस्माभिः तत्र ज्ञातव्या इत्युच्यते। सम्यक् इति कश्चन विचारः अत्र अकारान्तसर्वनामशब्दविषये सम्पन्नः। अधुना तावत् वयम् इतोपि केचन विशिष्टाः ये सन्ति विचाराः अत्र उक्ताः तान् विचारान् अपि द्रक्ष्यामः। किं कथयति अग्रे इति चेत् व्याख्याता तं पश्यामः। न च सर्वशब्दस्य, नाम एते विचाराः मूलेन प्रदत्ताः वर्तन्ते, परन्तु कदाचित् एते विचाराः अथवा एतान् विचारान् आदाय या शङ्का कदाचित् बुद्धौ उत्थिता भवति अथवा उत्तिष्ठेत्, तस्याः समाधानं कदाचित् वयम् अत्र प्राप्तुं शक्नुमः आदौ एव। सम्यक् तत्रोच्यते अग्रे। न च सर्वशब्दस्य बहुत्वव्यापकसर्वात्मकधर्मविशेषप्रवृत्तिनिमित्तकत्वात् बहुवचनमेव न्याय्यम् इति वाच्यम्। एवं खलु? नाम सर्वशब्दस्य यदा वयं प्रयोगं कुर्मः, कश्चन एकः एव जनः तत्र भवति, तस्य कृते एव वयं सर्वशब्दस्य व्यवहारं कुर्मः इति भवति वा? कश्चन एकः जनो वा, किमपि एकमेव वस्तु वा? एवं खलु? एकस्मिन् प्रकोष्ठे एकः बालकः, सर्वः बालकः अस्ति इति वदामः वा? न खलु? बहवः यदा तत्र बालकाः भवन्ति तदा खलु वयं वदामः सर्वः बालकः अथवा सर्वे बालकाः इति उभयथापि प्रयोगः भवति। पुनः तत्रापि एकत्वमेव प्रयोक्तव्यं वा बहुत्वं वा प्रयोक्तव्यम् इति तत्र जिज्ञासाः भवन्ति सर्वशब्दविषये। तस्य प्रयोगः कथं तद्विषये एव अत्र चर्चा क्रियमाणा वर्तते। पश्यन्तु, पुनः पङ्क्तिं पश्यन्तु। न च सर्वशब्दस्य बहुत्वव्यापकसर्वात्मकधर्मविशेषप्रवृत्तिनिमित्तकत्वात्, नाम बहुत्वं यद्भवति तस्य बहुत्वस्य व्यापकः कश्चन धर्मः, बहुत्वव्यापक सर्वत्वात्मक, एवं खलु? नाम बहुत्वे व्यापकं भवति यत् सर्वात्मकत्वम्, एवं खलु? नाम सर्वत्वं यद्भवति, सर्वत्वात्मकं सर्वत्वं यद्भवति तद् कस्मिंश्चित् एकस्मिन्नेव न भवति, बहुषु भवति इत्यर्थः। नाम तत्र बहुत्वे सर्वत्वं भवति इति अभिप्रायः, एवं खलु? कस्मिंश्चित् एकस्मिन्नेव सर्वत्वं न भवति, बहुत्वे सर्वत्वं भवति, बहुत्वव्यापकं सर्वत्वं भवति, एवं खलु? कथयति सर्वत्वात्मकधर्मविशेषप्रवृत्तिनिमित्तकत्वात्, नाम तादृशधर्मविशेषप्रवृत्तिनिमित्तकत्वं भवति कस्य? सर्वशब्दस्य। सरलभाषया कथयामि यदि, तर्हि सर्वशब्दः बहुत्वम् आश्रयति, एवं खलु? बहवः ये भवन्ति तेषां कृते सर्वशब्दस्य व्यवहारः क्रियते। तदा उच्यते बहुवचनमेव न्याय्यम् इति वाच्यं। तर्हि सर्वशब्दः बहुवचनान्तः एव वक्तव्यः।
तस्य एकवचनं द्विवचनं वा न वक्तव्यं। कुतः? यतः सर्वशब्दस्य व्यवहारः बहूनां कृते भवति, कस्मैचित् एकस्मै तु न भवति खलु, वा न वा? अथवा द्वाभ्यां सर्वशब्दस्य प्रयोगः न भवति। अतः बहुवचनत्वमेव प्रयोक्तव्यम् इति न च वक्तव्यम्, एवं न वक्तव्यम् इति पूर्वपक्षिणः कृते उच्यमानं वर्तते। एवं खलु? नाम एकत्वमपि भवति, अत्र बहुत्वमपि भवति, द्वित्वम्, एकत्वमपि भवति, द्वित्वमपि भवति, बहुत्वमपि भवति इत्यर्थः। तत्र कथयति, नाम कुतः, कथम् एकत्वं साधनीयं, कथं द्वित्वं बहुत्वं वा साधनीयं, तस्य युक्तिः अग्रे चर्चयति व्याख्याता। नाम युक्तिः अत्र प्रदर्शयन् वर्तते। कथयति, सर्वशब्दो हि बह्वयव आरब्धसमुदाये वर्तते। बहु अवयवारब्धसमुदाये वर्तते। कः? सर्वशब्दः। नाम बहुषु बहवः अवयवाः यस्मिन् समुदाये आरब्धाः भवन्ति, नाम यस्मिन् समुदाये बहवः अवयवाः सन्ति, बहूनाम् अवयवानाम् आरम्भः यस्मिन् समुदाये जायते, अथवा बहवः अवयवाः यस्मिन् समुदाये वर्तन्ते, समूहविशेषे समुदाये विशेषे भवन्ति, तादृशे अर्थे सर्वशब्दः प्रयुज्यते। कथयति, तत्र यदा अनुद्भूतावयवः समुदायः विवक्षितः तदा भवत्येकवचनम् इति। नाम तत्र तादृशः समुदायः यदा विवक्षितः भवति यस्य अवयवाः उद्भूताः न सन्ति, अनुद्भूताः एव वर्तन्ते, अर्थात् तस्मिन् विद्यमानानाम् अवयवानां पृथक् पृथक् यदा परिगणनविवक्षा न भवति, बहूनाम् एकः एव अयं समुदायविशेषः, तादृशः समुदायः यदा विवक्षितः भवति तदा एकवचनं भवति। 100 जनाः यद् उपविष्टाः सन्ति क्वचित् इति चिन्तयामः तर्हि सर्वः जनः, यद्यपि 100 अवयवाः तस्य जनभेदेन भवितुम् अर्हन्ति, परन्तु तत्र यदा तत्र अनुद्भूतावयवत्वं विवक्ष्यते, नाम तस्य अवयवाः नास्ति, समुदाय एव विवक्ष्यते, तदा एकवचनमपि सम्भवति। यथा सर्वो लोकः इति, न केवलं 100 जनाः इत्यादौ एव, लोकः, लोके सर्वमपि अन्तर्भवति खलु, सर्वस्यापि तत्र अन्तर्भावः भवति, अतः सर्वः लोकः इत्येवं रीत्यापि तत्र प्रयोगः कर्तुं शक्यः। एवं खलु? कुतः? लोके विद्यमानाः ये भिन्नाः अवयवाः वर्तन्ते, वृक्षः, नदी, तडागः, भवनं, मानवः, पशुः, किमपि, तेषां केनचन एकेन समुदायत्वेन एव यदा विवक्षा क्रियते तदा एकत्वमपि युज्यते इत्यर्थः। एवम् अग्रे उच्यते अनुद्भूतत्वम् अविवक्षितसङ्ख्याकत्वम् इति। तत्र अनुद्भूतत्वम् इति किम् इत्युच्यते, अविवक्षितसङ्ख्याकत्वं स्पष्टतया कथयति। नाम अविवक्षिता संख्या यस्य तद् अनुद्भूतत्वं भवति, अविवक्षितसङ्ख्याकत्वम् इत्युच्यते। नाम संख्यायाः विवक्षा न क्रियते, अस्य लोकस्य एतावत् संख्याकाः अवयवाः वर्तन्ते इति विवक्षा न क्रियते, तत्र एकेन समुदायेन एव सर्वं विवक्ष्यते, तद् अनुद्भूतत्वम् उच्यते, तत्र च एकवचनं सम्भवति इति अभिप्रायः। कथयति, यदा तु अनुद्भूतावयवकौ समुदायौ तदा द्विवचनम्। एवं खलु? उदाहरति चापि तत्र, यथा सर्वौ व्यूहौ, एवं खलु? एकः व्यूहः अस्ति, अपरः व्यूहः वर्तते, व्यूहे कश्चन एकः एव भवति इति नास्ति खलु,
व्यूहे तत्र युद्धेषु यथा व्यूहाः रच्यन्ते तत्र अश्वाः सन्ति, अश्वाः भवन्ति, जनाः भवन्ति, पदातयः भवन्ति, शस्त्रधारिणः भवन्ति, गजारोहिणः भवन्ति, एवं खलु। तर्हि तत्र द्वयोः अपि समुदाययोः पृथक् पृथक् अनुद्भूतावयवत्वं यदा विवक्षितं भवति, नाम एकः समुदायः यः वर्तते तस्य अन्तः विद्यमानानाम् अवयवानां सङ्ख्यानां विवक्षा नास्ति, सङ्ख्यायाः विवक्षा नास्ति, तदा अपरः समुदायः वर्तते तस्य अन्तः विद्यमानानाम् अवयवानां सङ्ख्यायाः सङ्ख्यात्वेन विवक्षा नास्ति, तदा एतादृशयोः समुदाययोः वचनार्थम् अपि द्विवचनं, समुदाययोः कथनार्थम् अपि सर्वशब्दात् द्विवचनस्यापि प्रयोगः भवितुम् अर्हति। अतः सर्वौ व्यूहौ इति उदाहरति। कथयति यदा तु उद्भूतावयवसमुदायः तदा बहुवचनम्, एवं खलु। नाम तस्य समुदायस्य उद्भूतावयव विवक्षा यदा जायते, अर्थात् विवक्षितसङ्ख्याकत्वं यदा भवति तदा बहुत्वमपि भवति। सर्वे जनाः इति, नाम शतं सङ्ख्याकाः यावन्तः भवन्ति ते सर्वे अपि इति, तदा बहुत्वस्यापि तत्र प्रयोगः भवति इति कश्चन विशेषः अत्र उक्तः वर्तते उद्ग्रन्थस्थः। यद्यपि मूले अयं विशेषो नोक्तः, तथापि कथम् अत्र द्वित्वम् एकत्वं बहुत्वं वा सम्भवति इत्यस्मिन् विषये कश्चन विचारः अत्र उक्तः वर्तते। यावत् शक्यं तस्य अवगमनाय अस्माभिः यत्नः कर्तव्यः। समीचीनम् इति प्रकृते कश्चन विशेषः सर्वशब्दविषये उक्तः। यतः वयं सर्वशब्दस्य सर्वाणि रूपाणि साधितवन्तः स्मः, अतः अन्ते तस्य विषये, तस्य प्रयोगविषये कश्चन विशेषः ग्रन्थकारेण अधुना उक्तः। सम्यक्। इदानीम् अग्रे कथयति व्याख्याता, पश्यन्तु। अथ के ते सर्वादयः शब्दाः, सर्वादयः एतदनन्तरं विसर्गः योजनीयः। तत्र किञ्चित् मम पुस्तके लेखनदोषः अस्ति, भवतामपि अस्ति, यदि सम्यक् कर्तव्यम्। अथ के ते सर्वादयः शब्दाः, अथवा आं सत्यम् एवमेव विसर्गः योजनीयः एव, अथवा सन्धिकार्येण मध्ये शकारः वा आगच्छेत्, श्चुत्वद्वारा भवतु। यदि भवतां शुद्धः अस्ति पङ्क्तिः एषा तर्हि तु कष्टं नास्ति, चिन्ता नास्ति। पृच्छति अथ के ते सर्वादयः शब्दाः, कति च ते, सर्वादयः शब्दाः के सन्ति, ते च कति वर्तन्ते इत्यत्राह। यद्यपि सामान्येन वयम् आरम्भात् वदन्तः एव स्मः यत् एते आहत्य 35 सन्ति, अतः तदेव अत्र मूले अपि कथयति सर्वादयश्च 35 इति। सर्वादिगणे पठिताः शब्दाः 35 वर्तन्ते इति। 35 इत्यस्य पदस्यापि रूपसिद्धिं कथयति। यद्यपि वयं विस्तरेण अग्रेपि पठिष्यामः समासेषु, परन्तु तत्र विग्रहं प्रदर्शयति, समासव्यवस्थां च 35 इति शब्दस्य दर्शयति। किं कथयति पश्यन्तु। 5 च 30 चेति द्वन्द्वः, एवं खलु। अनयोः द्वन्द्वः भवति, समाहारद्वन्द्वः भवति, 35 इति उपयुज्यते। अग्रे प्रकारान्तरेणापि अत्र समासं साधयति। किं कथयति 5+30 इति, नाम 5+30 अपि 35 भवति। 5+30 इत्यत्र अधिकशब्दः यः वर्तते तस्य लोपः भवति। कथं शाकपार्थिवादित्वात् तत्पुरुषो वा, नाम द्वन्द्वः पूर्वमुक्तः, शाकपार्थिवादित्वात् प्रकृते तत्पुरुषः अपि वक्तुं शक्यः इत्यपि उच्यते। शाकपार्थिवादिनां सिद्धये उत्तरपदलोपस्योपसङ्ख्यानम् इति किञ्चन वार्तिकं वयम् अग्रे पठिष्यामः। तत्र पञ्चभ्यः अधिका पञ्चाधिका, एवं खलु।
तत्र पञ्चमी समासः अधिक इति शब्दस्य लोपः भवति। पञ्चाधिकास्त्रिंशत् पञ्चाधिकास्त्रिंशत् इति विग्रहे सति अधिकशब्दस्य लोपः भवति। 35 इति एव अवशिष्यते। स्त्रीलिङ्गे एषा संख्या भवति, अथवा अयं संख्यावाचकः शब्दः स्त्रीलिङ्गे भवति। 20 इत्यतः आरभ्य 20शब्दादारभ्य 90 यावत् सर्वाः संख्याः स्त्रीलिङ्गे भवन्ति। अस्तु, अग्रे कथयति संख्यायास्तत्पुरुषोपसङ्ख्यानम् इति डच् तु समासान्तो न भवति अन्यत्राधिकलोपादित्युक्तेः इति पङ्क्तिः, इति या पङ्क्तिः वर्तते, सः एतां पङ्क्तिं पूर्णतया अवगन्तुं शक्ष्यति येन समासस्य सामान्यः परिचयः सम्प्राप्तः वर्तते। बहुव्रीहिसमासः अपि पठितः वर्तते। यद्यपि एषा चर्चा अग्रे समासप्रकरणे उपस्थिता भविष्यति, तथापि अत्र किञ्चिदिव समन्वयनं कृत्वा वयम् अग्रे गच्छामः। यथा 35 शब्दे कः समासः इत्यादि विचारः अत्रत्यः प्रमुखः विचारः नास्ति। अत्रत्यः प्रमुखः विचारः तु भिन्नः एव वर्तते। तथापि व्याख्यात्रा उच्यमानं वर्तते, अतः वयं यथाशक्ति अत्र समन्वयनं निश्चयेन करिष्यामः। समीचीनं। तत्र वार्तिकमस्ति एकं, किं संख्यायास्तत्पुरुषस्योपसङ्ख्यानम् तेन नाम संख्यायाः संख्यावाचकात् शब्दात् तत्र डच् प्रत्ययः वक्तव्यः समासान्तः तत्पुरुषे गम्यमाने, यदि तत्र तत्पुरुषेण तस्याः संख्यायाः विग्रहः कृतः भवति। यथा अत्र अस्माभिः 35 इत्यत्र तत्पुरुषसमासः अपि स्वीकृतः एकस्मिन् पक्षे। 35 इत्यत्र तर्हि प्रकृते तत्र डच् इति समासान्तप्रत्ययेन भाव्यम् इति वदति। तर्हि 35 इत्यस्मादपि यदि डच् स्यात् तर्हि का स्थितिः स्यात्? 35 डचः अ अवशिष्येत्, 35 अ। तदनन्तरं 35 इत्यत्र यः टी भागः अस्ति अत्, तस्य लोपः स्यात्। 35 अ, डचः अ अवशिष्टः खलु, सः तत्र युक्तः स्यात्, 35 इति स्यात्। ततः 35 अथवा 35 इति अनिष्टं रूपं स्यात्। रूपं तु किम् अपेक्षितं? 35 इत्येव अपेक्षितं। तर्हि तेन वार्तिकेन प्रकृते डच् प्रत्ययः प्राप्तः वर्तते। डच् प्रत्ययः यदि स्यात् तर्हि तत्कारणात् टेर् लोपः अपि अत्र भवति, तत्सर्वम् अग्रे पठिष्यते। परन्तु सः अत्र नापेक्षितः, सः लोपः, सः प्रत्ययः एव अत्र नापेक्षितः। तर्हि कथं तस्य निवृत्तिः इति चेत् अग्रे तस्य उपायं कथयति। किम्? अन्यत्राधिकलोपादित्युक्तेः भाष्ये वार्तिकं पठितम् एकं। किम्? अन्यत्र अधिकलोपात्, अर्थात् लोपात् अन्यत्र अर्थात् अधिकलोपात् अन्यत्र एव डच् प्रत्ययः भवति इति। अधिकलोपात् अन्यत्र एव, अधिकलोपे तु न, नाम यत्र अधिकलोपः जातः भवति यादृशतत्पुरुषसमासे तादृशसमासे डच् प्रत्ययः न भवति इति वार्तिकान्तरमेव उक्तं वर्तते। तर्हि प्रकृते वयं पश्यन्तः स्मः 35 इत्यत्र अधिक इति शब्दस्य लोपः अस्माभिः कृतः वर्तते। अतः तस्य अधिकलोपप्रसङ्गे डच् प्रत्ययः अन्यत्राधिकलोपात् इति वार्तिकेन न सम्भवति, तस्य निवृत्तिः भवति। अतः डच् प्रत्ययः एव न भवति। डच् प्रत्ययः एव यदि न भवति तर्हि डच् प्रत्ययं निमित्तीकृत्य यः टिलोपः, सः टिलोपः अपि अत्र न प्रवर्तते इति अर्थः। सम्यक्। तर्हि अयं विचारः यद्यपि विस्तरेण समासेषु अस्माभिः पठिष्यते, तथापि यावत् शक्यं भवति अत्र अवगन्तुं यत्नः विधेयः। पूर्णतया सद्यः नापि अवगतं चेदपि नास्ति तत्र क्लेशः। भवतु।
तर्हि एतावत्तु अवगतमेव मूले यदुक्तं किं सर्वादयश्च पञ्चत्रिंशत् नाम सर्वादिगणे पठिताः शब्दाः आहत्य तत्र 35 भवन्ति। सम्यक् कथयति अग्रे। मूले पठति आदौ किं कांश्चन सर्वादिगणे पठितान् शब्दान् सर्व विश्व उभ उभय डतर डतम अन्य अन्यतर इतर त्व त्व नेम सम सिम् इति। प्रकृते त्व त्व इति द्विः पठितं वर्तते खलु, तयोः तद् सः पाठः अशुद्धः। तत्र त्व त्व इति द्विः पाठस्य प्रयोजनं किं? द्विः न खलु पठ्येत। आम्, अत्र यः प्रथमः वर्तते सः त्वत् इति वर्तते। त्वत् इति शब्दः, तस्य अन्ते तत्र तकारः योजनीयः। भवतां पुस्तके यदि पाठः शुद्धः तर्हि तु क्लेशः नास्ति। तर्हि तु त्वत् इत्येव। यदि एतत् मोतिलाल् बनारसिदास् इति प्रकाशनमस्ति तत्र त्व इति जातं वर्तते, उभय शब्दद्वयमपि त्व त्व एवं रीत्या दृश्यमानं वर्तते, तथा न, तत्र किञ्चित् परिष्कुर्वन्तु। त्वत् त्व नेम समसिं। सम्यक् पुनः वदामि, सर्व विश्व उभ उभय डतर डतम अन्य अन्यतर इतर त्वत् त्व नेम सम सिम्, एवं खलु। 14 एते शब्दाः वर्तन्ते। अग्रे कथयति व्याख्याता, पूर्वपरावरेति। तत्र कथयन्नस्ति, मूले पश्यन्तु, पूर्वपरावरदक्षिणोत्तरापराधराणि व्यवस्थायामसंज्ञायां। किमिदम्? एतदस्ति किम् इति कथयति। पश्यन्तु, तस्य अग्रे संख्या लिखिता अस्ति गसु एकम् इति, नाम सा संख्या वर्तते। गसु गसु अर्थात् गणसूत्रम् एकम्। तत्र व्याख्याता कथयति, गणान्तर्गतं सूत्रं नाम गणस्य अन्तः विद्यमानम् इदं सूत्रं भवति। किम्? एतदेव पूर्वपरावरदक्षिणोत्तरापराधराणि। कथयति, व्यवस्थायाम् असंज्ञायां च पूर्वादीनि 7 सर्वादिगणप्रविष्टानि वेदितव्यानि इत्यर्थः। पश्यन्तु, कति शब्दाः सन्ति अस्मिन् सूत्रे? पूर्व, पर, अवर, दक्षिण, उत्तर, अपर, अधर, एते 7 शब्दाः वर्तन्ते। परन्तु एते विशिष्टे कस्मिंश्चित् अर्थे एव तत्र सर्वनामसंज्ञां भजन्ते। तदेव उक्तं, व्यवस्थायाम् असंज्ञायां च, नाम व्यवस्थायाम् असंज्ञायां गम्यमानायां च पूर्वादीनि, नाम एतानि 7 यानि शब्दस्वरूपाणि वर्तन्ते। तदेव कथयति, पूर्वादीनि 7 सर्वादिगणप्रविष्टानि वेदितव्यानि इत्यर्थः। नाम इमानि अपि सर्वादिगणे सन्ति। तर्हि 21 जाताः खलु एतावत्। नाम अस्मात् सूत्रात् 7 शब्दाः स्वीक्रियन्ते गणसूत्रात्। पूर्वम् अस्माभिः तत्र 14 शब्दाः पठिताः, 21 सम्पन्नाः। ततः कथयति, सर्वनामसंज्ञा तु सर्वादीनि सर्वनामानि इत्येव सिद्ध्यति। एतेषां सर्वनामसंज्ञा केषां? पूर्वपरावरदक्षिणोत्तरापराधराणि, एतेषां 7 सर्वनामसंज्ञा तु सर्वादीनि सर्वनामानि इत्यनेन सूत्रेण एव वक्तव्या। तत्र अग्रे कथयति, स्वमज्ञाति इति अन्तरं बहिः इति च गणसूत्रद्वयम् एवमेव योज्यम्। अग्रे पश्यन्तु, मूले पश्यन्तु, स्वमज्ञातिधनाख्यायां स्वम् अज्ञातिधनाख्यायाम् इति विग्रहः। अन्तरं बहिर्योगोपसंज्ञानयोः, तत्र अन्तरम् इति एकः शब्दः पठितः। तयोः नाम एतत् गणसूत्रद्वयम् इतोपि पठितं वर्तते। तत्सूत्रद्वयविषये कथयति, नाम स्वमज्ञाति इति व्याख्यातारं पश्यन्तु। स्वमज्ञाति इति अन्तरं बहिः इति च गणसूत्रद्वयम् एवमेव योज्यम्।
नाम यथा प्राक्तनं सूत्रं योजितं तद्वत् अनयोः अपि अत्र योजनम् अथवा गणपाठे अनयोः पाठः अवगन्तव्यः। नाम एतत् सूत्रत्रयं यदत्र पठितं वर्तते तत् सूत्रत्रयम् अष्टाध्याय्यामपि वर्तते, सर्वादिगणे अपि पठितं वर्तते, एवं खलु। अष्टाध्याय्यामपि एतानि सूत्राणि वर्तन्ते, सर्वादिगणे अपि एतानि सूत्राणि पठितानि वर्तन्ते, वा न वा? अष्टाध्याय्यां तावत् इमानि सूत्राणि पठितानि, पुनः अत्र गणे अपि पठितानि, अत्र किं प्रयोजनं स्यात् इति चेत् तत्सर्वमपि पश्चात् स्फुटीभविष्यति, अग्रे मूले एव वक्ष्यते तस्य प्रयोजनम्। अतः तर्हि द्वाविंशः शब्दः कुतः ग्राह्यः? स्वमज्ञाधनाख्यायाम् इत्यस्मिन् सूत्रे स्वशब्दः यः पठितः सः अत्र ग्राह्यः। त्रयोविंशः अन्तरं बहिर्योगोपसंज्ञानयोः इत्यस्मिन् सूत्रे अन्तर इति शब्दः यः पठितः सः ग्राह्यः। आहत्य नवशब्दाः एतत् सूत्रत्रयात् स्वीक्रियते। पूर्वापरापरदक्षिणोत्तरापराधराणि सप्त एते, स्वमज्ञाधनाख्यानाम् इत्यतः स्वम् इति एकम्, अन्तरं बहिर्योगोपसंज्ञानयोः इत्यतः अन्तरम् इति एकम्। स्वमज्ञादिधनाख्यायाम् इत्यत्र स्वम् इति इत्येव शब्दः, अज्ञादिधनाख्यायाम् इति तु तत्र अर्थविशेषचर्चा वर्तते तस्मिन् पदे। एवम् अन्तरं बहिर्योगोपसंज्ञानयोः इत्यत्र सर्वनामसंज्ञकः शब्दः एक एव अन्तर इति। बहिर्योगोपसंज्ञानयोः इति तु तत्र अर्थविषयिणी भिन्ना चर्चा वर्तते, शब्दस्तु तत्र एक एव। अतः एतत् सूत्रत्रयात् आहत्य अस्माभिः नवसङ्ख्याकाः शब्दाः स्वीक्रियन्ते। एवं खलु, त्रयोविंशतिः एतावता जाताः। अग्रे कथयति, व्यवस्थादिशब्दाः अग्रे मूले एव व्याख्यास्यन्ते। नाम यथा स्वमज्ञाधनाख्यायां ततः पूर्वम् एवं पूर्वपरावरदक्षिणोत्तरापराधराणि व्यवस्थायाम् असंज्ञायाम् इति खलु उच्यते। तद्व्यवस्थायाम् असंज्ञायाम् इत्यादयः ये शब्दाः वर्तन्ते ते तु अग्रे मूले एव वक्ष्यन्ते, मूले एव तेषां व्याख्या करिष्यते। यतः तानि सूत्राणि नाम इमानि एतत् सूत्रत्रयम् अष्टाध्याय्यां विद्यमानं सूत्रम् अपि भवति। अतः अग्रे यदा तयोः व्याख्यानक्रमः उपस्थितः भविष्यति तदैव तत्र स्पष्टता अस्माभिः करिष्यते इति कथयति। मूले एव व्याख्यास्यन्ते। तत्र अज्ञातिधनाख्यायाम् इति पदमपि ज्ञातिः का भवति, ज्ञातिः का भवति, धनाख्या का, तत्सर्वम् अग्रे व्याख्यास्यते। अनन्तरं बहिर्योगोपसंज्ञानयोः, तत्र बहिर्योगोपसंज्ञानयोः इत्येतस्यापि अर्थविषये अग्रे एव तत्र व्याख्या करिष्यते। अग्रे इति शब्दः सर्वादिगणसमाप्तिद्योतनार्थः। नाम प्रकृते इति अन्यान् शब्दान् अपि पठित्वा अन्ते इति लिखति। मूलं पश्यन्तु, मूलं प्रति आगच्छन्तु। अन्तरं बहिर्योगोपसंज्ञानयोः एतदनन्तरं पश्यन्तु किमस्ति, त्यद्, तद्, यद्, एतद्, इदम्, अदस्, एक, द्वि, युष्मद्, अस्मद्, भवतु, किं, 12 सन्ति खलु एते। त्रयोविंशतिः पूर्वं जाताः आसन्, 12 इमे, आहत्य 35 सञ्जाताः खलु। एवं किल। इति अन्ते इति कथयति। इति नाम इति शब्दम् अपि भवन्तः कदाचित् सर्वादिगणे एव पठितः अयं शब्दः इति न चिन्तयन्तु। अतः व्याख्याता तत्र स्पष्टं करोति, इति शब्दः सर्वादिगणसमाप्तिद्योतनार्थः। नाम एतावत्पर्यन्तं सर्वादिगणः समाप्तः। एतावन्तः 35 शब्दाः अस्मिन् गणे वर्तन्ते। एतान् शब्दान् अस्मिन् गणे भवन्तः अवगच्छन्तु। अतः तद्योतनाय प्रकृते इति शब्दः पठितः वर्तते इति भावः। सम्यक्। अग्रे कथयति,
तत्र विश्वशब्दोऽपि सर्वशब्दवदेव द्वितीयः शब्दः। इदानीं सर्वोऽपि विचारः अग्रे अस्माभिः कर्तव्यः वर्तते। तत्र एकैकं शब्दमादाय विचारः कर्तव्यः वर्तते। सर्वशब्दविषये तु अस्माभिः पठितं पूर्वं, तस्य रूपाणि कथं सिद्ध्यन्ति इत्यादि सर्वमपि पूर्वं ज्ञातम्। इदानीम् अत्र उच्यमानं वर्तते अग्रे द्वितीयः शब्दः कः आसीत् पश्यन्तु। विश्व इति शब्दः वर्तते खलु, तस्य शब्दस्य विषये कथितं विश्वशब्दोऽपि सर्वशब्दवदेव। नाम यथा सर्वशब्दस्य अर्थः, यथा च तस्य व्यवस्था अस्माभिः पठिता अकारान्तपुल्लिङ्गपक्षे, एवं खलु। सर्वादिगणे पठिताः शब्दाः सर्वेषु लिङ्गेषु भवन्ति, एवं खलु। अतः सद्यः वयं पुल्लिङ्गे तेषां व्यवस्थां पठन्तः स्मः। सर्वादिगणे अपि अकारान्तपुल्लिङ्गशब्दानां विषये अस्माभिः ज्ञायमानं वर्तते। तत्रापि एतावता केवलस्य प्रथमस्य सर्वशब्दस्य विषये एव ज्ञातं वर्तते। विश्वशब्दः अपि तद्वदेव वर्तते, नास्ति तत्र यत्किञ्चिदपि परिवर्तनम्। अर्थोऽपि स एव, अन्यानि रूपाणि अपि यथा सर्वशब्दस्य साधितानि तथैव सर्वाणि अपि अन्यानि रूपाणि अस्यापि भवन्ति इति। सम्यक्। एतावान् विषय एव अद्य अस्माभिः पठ्यते अस्मिन् पाठे। अत्रैव अयं पाठः उपसंहरिष्यते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च अजन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे तत्र एषः 30 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।